हरि ओम हरि ओम। ओम देहि सौभाग्यम आरोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जेहि। उपस्थिताः सर्वे छात्राः पठितुम् इच्छुकाः पठितुम् इच्छुकाः समेपि छात्राः अस्मिन् गणे संयुक्ताः अस्माकं सर्वेपि छात्राः पुनः अद्य कारकप्रकरणस्य षष्ठीकारकप्रकरणं पाठनाय अहम् उपस्थितोऽस्मि अद्य। तत्र यस्मात् सूत्रादारभ्य पाठः प्रारभ्यते, यस्मात् सूत्रादारभ्य पाठः प्रचलिष्यति तद् सूत्रमस्ति प्रेस बृहोर हविषो देवता संप्रदाने। देवतायाः संप्रदाने देवता संप्रदाने इति षष्ठी तत्पुरुष समासः। अथ च देवता संप्रदाने इत्यत्र सप्तम्याः संप्रदाने इति सप्तमी, या सप्तमी तस्याः विषयत्वमर्थः। अतः देवता संप्रदान विषये षष्ठी विभक्ति भवति। कुत्र च भवति त हविषः हविरूपं कर्म यत्र विद्यते। हविरूपं हविषरूपं कर्म यत्र विद्यते तत्र देवता संप्रदाने विषये देवता संप्रदाने अर्थे शेष कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्ति भवति। किन्तु कस्मात् धातोः कर्मणः शेषत्वेन विवक्षायां षष्ठी भवति तत्र धातुद्वयम् उपात्तं प्रेस बृहोः। प्रेस इति मध्यम पुरुषस्य लोट लकार मध्यम पुरुषस्य एकवचनस्य रूपम् इदमिति प्रेस इति। इण गतौ इसु इच्छायां तुदादिः अर्थात इच्छार्थकः इस धातुः वर्तते। इस यस प्रयोगः भवति इक्षति। तो दिवादिगण पठितः यः इस धातुः तद्धातोः लोट लकार मध्यम पुरुष एकवचनस्य रूपं भवति प्रा इत्युपसर्गे कृते प्रेस इति। बृहोः इति ब्रुव धातोः षष्ठ्यैकवचनं रूपं ब्रुवः इति। इकस्तिपौ धातु निर्देशानन्तरं या अपप्रत्ययानन्तरं ब्रुवः इति षष्ठ्यैकवचने भवति। तत्र प्रेस्र इति लोट लकार मध्यम पुरुष एकवचनस्य रूपस्य सत्वेन तत् साहचर्यात् ब्रुवधातोः अपि ब्रुवधातोः यद् रूपं तत्र लोट लकार मध्यम पुरुष एक वचन सत्वे एव ब्रुवधातोः यत् कर्म तस्य कर्मणः शेषत्व विवक्षायां षष्ठी। एवमेव इस धातोः यत् कर्म तत्कर्मणः तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी। किन्तु लोट लकार मध्यम पुरुष एक वचने एव भवति साहचर्यात्। यदि लोट लकारस्य प्रथम पुरुषस्य रूपं भविष्यति चेत् अथ च अन्येषां लकाराणां यदि क्रियारूपं भविष्यति चेत् तदा अनेन सूत्रेण कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्ति न करिष्यति। अनेन सूत्रेण षष्ठी विभक्त्याः विधानं नैव करिष्यते। अतः इदं निष्कर्षेण वक्तुं शक्यते यदनेन सूत्रेण तत्रैव षष्ठी विभक्तिः भवति यत्र लोट लकार मध्यम पुरुष एकवचनस्य रूपं भवति। एवमेव ब्रुवधातोः लोट लकारस्य मध्यम पुरुष एकवचनस्य रूपं यत्र भविष्यति यत्र च भवति तत्रैव अनेन सूत्रेण षष्ठी विभक्तिः। यथा उदाहरणं दत्तं अस्य सूत्रस्य
किम् अस्ति अग्नये छागस्य हविषो वपायाः मेधसः तो अग्नये छागस्य हविषो वपायाः मेधसः प्रेस तो प्रेस इति प्रापूर्वक इस धातोः लोट लकार मध्यम पुरुष एक वचनस्य रूपम तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं कुत्र विद्यते छाग पदार्थे विद्यते इदं यद् वाक्यम् अस्ति तद् वाक्यं मंत्रैक घटकं विद्यते संपूर्णमस्ति एकः मंत्रः तद् मंत्रस्य घटकीभूतम् इदं वाक्यमस्ति अतः वपायाः इत्यस्य न किमपि प्रयोजनं मेधसः इत्यस्य न किमपि प्रयोजनमस्ति छागस्य यतः इस धात्वर्थ प्रापूर्वक इस धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते छाग पदार्थे अतः तद छाग पदार्थस्य यदा कर्म छाग पदार्थ वृत्ति कर्मत्वस्य यदा शेषत्वेन विवक्षा क्रियते तदा षष्ठी विभक्ति भवति। अत्र अग्रे किमस्ति यद् देवता संप्रदाने हविषः इति तो हविः इति कर्म रूपम हविः कर्म कस्य कृते भवति तो हवि रूपम यत् कर्म तत्कर्म देवतानां कृते एव भवति अतः अतएव उक्तं वाक्ये हविषः इति अतः एवंच देवतोद्देश्यक यद्द्रव्यत्यागः सद्रव्यत्यागः हविरूपः वर्तते अतः अत्र देवता विद्यते अग्नि इति तद उद्देश्य तद अग्निरूपम देवताम उद्देश्य हविर्विधीयते अतः संप्रदानार्थस्यापि समन्वयः भवति एवं रीत्या छाग पदे अत्र षष्ठी विभक्तिः एवमेव यदि अनुपसर्गक ब्रू धातु विद्यते पश्यन्तु ब्रूहि इति इदमपि क्रियावाचकं पदं लोट लकार मध्यम पुरुष एक वचनस्यैव इदम रूपम् अतः लोट लकार मध्यम पुरुष एक वचनस्य क्रियावाचकस्य पदस्य सत्वे एव तद्धात्वर्थ क्रिया निरूपितस्य कर्मत्वस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति। उदाहरणं तु इदं वाक्यमेव अत्र ब्रूहीति क्रियावाचक पद प्रयोगेपि ब्रूधात्वर्थ क्रिया निरूपितं कर्मत्वं छागे विद्यते अतः छागनिष्ठं यद् कर्मत्वं तस्य कर्मत्वस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति। अग्रिमं सूत्रमस्ति कृत्वर्थ प्रयोगे काले अधिकरणे कृत्वा अर्थः यस्य सः कृत्वर्थः यस्य सः कृत्वर्थः तो कृत्वा अर्थः कस्य प्रत्ययस्य भवति तो क्रियाभ्यां संख्यायाः क्रियाभ्यां वृत्तिगणने कृत्वसुच इत्यनेन सूत्रेण यः सुच प्रत्ययः सः कृत्वर्थकः विद्यते एवंच संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इत्यनेन सूत्रेण विधीयमानः यः कृत्वसुच प्रत्ययः तत्र कृत्वसुच प्रत्ययस्य यः अर्थः तत्समानार्थकः यदि अन्यः कश्चन प्रत्ययः अस्ति तद् प्रत्यय निष्पन्नं यद् क्रियावाचकं पदं तत्र तत्प्रत्यय निष्पन्नं यद् क्रियावाचकं पदं तस्य प्रयोगे प्रयोगः शब्दवृत्तिधर्मः
प्रयोगत्वं नाम शब्दवृत्ति धर्मत्वं यतो हि प्रयोगः उच्चारणं शब्दस्य उच्चारणमेव भवति। एवंच कृत्वसुच प्रत्ययः येन धातुना जातः तद कृत्वसुच प्रत्यय निष्पन्नं यद प्रातिपदिकं विद्यते तद घटकीभूतः यः धातुः तद धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तद कर्मत्वस्य शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति। यथा उक्तम उदाहरणं कुत्र भवति तो यत्र कालवाचकः शब्दः अधिकरण रूपे स्यात्। काले अधिकरणे अर्थात कालवाचकः शब्दः अधिकरणत्वेन स्यात्। यदि कालवाचकः शब्दः अधिकरणत्वेन न भविष्यति चेत तदा कृत्वसुच प्रत्ययस्य सत्वेपि कृत्वसुच प्रत्यय निष्पन्नस्य प्रातिपदिकस्य सत्वेपि वाक्ये प्रयोगेपि वाक्ये उच्चारणेपि षष्ठी विभक्तिः नैव भविष्यति। यथा उदाहरणमस्ति पंचकृत्वा अन्नः भोजनम। तो देवदत्तः पंचकृत्वा अन्नो भोजनम। अत्र पंचकृत्वा इति वद्यते। तो पंचकृत्वा इत्यनेन किं भवति अर्थात एकस्मिन् दिने पंचवारं भोजनं करोति। एकस्मिन् दिने पंचवारं भोजनं करोति। अत्र पंचन संख्यावाचक पंचनिति शब्दात् संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इत्यनेन सूत्रेण यदा कृत्वसुच प्रत्ययः भवति तदा पंचकृत्वस् इति प्रयोगः सकारस्य रुत्वे अथ च पूर्वस्य दीर्घे कृते पंचकृत्वा इति भवति। सकारस्य ऋत्व विसर्गे कृते पंचकृत्वः अपि भविष्यति। तो पंचकृत्वा इत्यस्य किमर्थं क्रियाभ्यः वृत्तिगणने अर्थात यस्याः क्रियायाः पुनर्जन्म भवति। यस्याः क्रियायाः पुनः पुनः आवृत्तिः क्रियते। तो कस्याः क्रियायाः अत्र पुनः पुनः आवृत्तिः क्रियते तो भोजन क्रियायाः। तो भोजन क्रियायाः आवृत्तिः एक अन्नात्मके दिने क्रियते। अतः अत्र कालवाचकः यह अन्न शब्द कालवाचकः यह अहन शब्दः सह अहन शब्दः अहन पदवाच्यः अधिकरणत्वेन जातम्। अधिकरणं च जातम् कस्य भोजन क्रियायाः अधिकरणं कालवाचकः आहन पदवाच्यः एक दिनात्मकः 24 होरात्मकः कालः एव। अतः कालवाचकम् अधिकरणं च विद्यते अहन शब्दः एवंच अहन शब्दे अत्र षष्ठी विभक्तिः। अधिकरणे शेषे षष्ठी अर्थात शेषे षष्ठी इत्यनेन किम् आयाति कि षष्ठी शेषे इत्यनेन इत्यस्मात् सूत्रात् अत्र शेषपदस्य अनुवृत्तिः। यद्यपि तद अधिकरणं विद्यते अहन शब्दः अधिकरणत्वात् तत्र सप्तमी विभक्तिः प्राप्ता किन्तु तस्य अधिकरणस्य यदा शेषत्वेन विवक्षा क्रियते तदा अत्र षष्ठी विभक्तिः। अतएव उक्तं पंचकृत्वा अन्नः भोजनम्। एवमेव द्विरन्नः अत्र सुच प्रत्ययः अत्र कृत्व सुच प्रत्ययः नास्ति किन्तु मात्र द्वित्रिभ्यां सुच इति सूत्रमस्ति। तो द्विशब्दात् अत्र सुच प्रत्ययः विद्यते। संख्याभ्यः क्रियाभ्यः वृत्तिगणने कृत्वसुच इत्यनेन सूत्रेण विधीयमानः यः कृत्वसुच प्रत्ययः तस्य कृत्यसुच प्रत्ययस्य यः अर्थः तत् समानार्थकः एव विद्यते सुच प्रत्ययः।
अतः यथाकृत सुच प्रत्यय निष्पन्न शब्द प्रयोगे षष्ठी विभक्ति भवति अधिकरणवाचकस्य अधिकरणवाचकात् कालशब्दात् अधिकरणसंज्ञकात् कालशब्दात् तदवत सुच प्रत्यय निष्पन्नं प्रातिपदिकं विद्यते दुहि इति। तद शुचि प्रत्यय निष्पन्न प्रातिपदिकस्य यस्मिन् वाक्ये प्रयोगः यस्मिन् वाक्ये तस्य घटकत्वेन उच्चारणं तत्रापि कालवाचके अहन शब्दे षष्ठी विभक्ति भवति। यतः देवदत्तः द्विअह्नः भोजनम्, अर्थात एकस्मिन् दिने देवदत्तः वारद्वयं भोजनं करोति। एकस्मिन् दिने देवदत्तः भोजनक्रियायाः वारद्वयं देवदत्तेन वारद्वयं विधीयते भोजनक्रिया। तो दुरन्नः भोजनम् इत्यत्रापि अहन शब्दः अधिकरणवाचकः। कस्य अधिकरणमस्ति अहन शब्दः? तो भोजनक्रियायाः अधिकरणं। तदा दिने एव भोजनक्रियायाः वारद्वयं विधानं भवति, वारद्वय जन्म भवति। अतः तद अधिकरणवाचकात् अन्न शब्दात् शेषत्वेन विवक्षायां षष्ठी विभक्ति द्विरन्नो भोजनम्। शेषेति किं? यदा शेषत्वेन विवक्षा न क्रियते चेत् कालवाचकस्य अधिकरणसंज्ञकस्य कालवाचकस्य यदा शेषत्वेन विवक्षा न क्रियते किंतु अधिकरणत्वेनैव विवक्षा क्रियते तदा द्वितीया विभक्तिः न भवति, तदा तु सप्तमी विभक्तिरेव द्वि अहनि भोजनम् अहनि अध्यापनम्। अत्र हि क्रिया किं विद्यते? अध्यापनक्रिया। अध्यापनक्रियायाः एकस्मिन् दिने वारद्वयम् आवृत्तिः भवति, किन्तु तत्र अध्ययनक्रियायाः अधिकरणं यत् 24 होरात्मकः यः कालः तद् कालवाचकः यः अहन शब्दः तस्य अहन शब्दस्य अधिकरणत्वेन विवक्षा अस्ति। अहन शब्दात् अधिकरणत्वेनैव विवक्षा विद्यते क्रियायाः, न तु शेषत्वेन। यदा शेषत्वेन विवक्षा न क्रियते तदा अत्र सप्तमी विभक्तिः एव भवति, द्वितीया षष्ठी विभक्तिः नैव भवति। द्विरध्ययनम्। अग्रिमं सूत्रमस्ति कर्तृकर्मणोः कृति। अग्रिमं सूत्रमस्ति कर्तृकर्मणोः कृति इति सूत्रम्। अस्य सूत्रस्य व्याख्यानं करोति कर्तृ च कर्म च इति कर्तृकर्मणि तयोः कर्तृकर्मणोः कृति। क्रि धातोः पूर्वं किप प्रत्ययः, किप प्रत्ययस्य सर्वापहारी लोपः, अनन्तरं तुगागमः, तुगागमेनन्तरे सति तुगागमे कृते सति कृत इति भवति हलन्त कृत शब्दः। तत्र तकारः हलन्तः, तस्य शब्दस्य हलन्त कृत शब्दस्य सप्तमी एकवचने रूपं भवति कृति इति। तो कर्तृकर्मणोः कृति अर्थात कृत इति प्रत्ययस्य बोधकः, अर्थात यस्माद् धातोः यः कृत प्रत्ययः कृत संज्ञकः प्रत्ययः तद प्रत्यय निष्पन्नं यद प्रातिपदिकं साध्य रूपा सिद्धा रूपा क्रियावाचकं प्रातिपदिकं तद प्रकृतिभूतः कृत प्रत्ययस्य प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद कर्मत्वं यच्च कर्तृत्वं तयोः कर्तृकर्मणोः षष्ठी विभक्तिः भवति। यथा अस्य उदाहरणं किं दत्तमस्ति? उदाहरणं दत्तं कृष्णस्य कृतिः। कृष्णस्य कृतिः इत्यत्र क्री धातुः विद्यते।
क्री धातोः अर्थः उत्पत्ति अनुकूलो व्यापारः। तो उत्पत्ति अनुकूलो व्यापारः यत्र भवति सह भवति कर्ता, अर्थात धात्वर्थ धात्वर्थः यः व्यापारः सह व्यापारः कर्तृत्व निर्वाहकः। धात्वर्थ व्यापार जन्यञ्च यत् फलं तत् फलं कर्मत्व निर्वाहकः। एवञ्च किं वक्तुं शक्यते यद् धात्वर्थः यः व्यापारः तस्य व्यापारस्य यः आश्रयः तस्य कर्तृसंज्ञा भवति। धात्वर्थः यः व्यापारः तद् व्यापारजन्यं यत् फलं तत् फलस्य आश्रयः कर्म संज्ञा भवति। एवं रीत्या इदमपि वक्तुं शक्यते यद् धात्वर्थ व्यापारः कर्तृत्व निर्वाहकः, धात्वर्थ व्यापारजन्यं फलं कर्मत्व निर्वाहकम्। एवञ्च कर्तुः षष्ठी विभक्तिः भवति, अथ च कर्मणि षष्ठी विभक्तिः भवति। यथा जगतस्य कृतिः इत्यत्र क्री धातुः विद्यते। अक्तिन प्रत्यय प्रकृतिभूतः धातुः क्री धातुः, तद्धात्वर्थ प्रधानीभूतो व्यापारः उत्पत्ति अनुकूलो व्यापारः, तस्य व्यापारस्य आश्रयः कृष्ण इति कृष्णवाचकं पदं तस्य व्यापारस्य आश्रयः कृष्ण इति विद्यते। अतः कृष्ण शब्दस्य कर्तृसंज्ञा। तस्मिन् कर्तरि षष्ठी विभक्तिः कृष्णस्य कृतिः। देवदत्त कृष्णः कर्ता जगतः, कृष्णः जगतः कर्ता। तो कर्ता इत्यत्रापि त्रिच प्रत्ययः। त्रिच प्रत्ययस्य अर्थः किं भवति? कर्ता एव, आश्रय अर्थे। अतः कर्ता इत्यस्य अर्थः भवति क्री धातोः उत्पत्ति अनुकूल व्यापाराश्रयः। तो उत्पत्ति अनुकूलः यः व्यापारः तद् व्यापारजन्यं फलं विद्यते उत्पत्तिरिति, तद् उत्पत्ति रूपस्य फलस्य आश्रयः प्रकृते विद्यते जगत् इति। अतो अत्र उत्पत्ति रूपं यद् फलं तद् फलं जगन्निष्ठ कर्मत्व निर्वाह, तद् फलं जगन्निष्ठ कर्मत्व निर्वाहकम्। किं कथया किमुच्यते? यद् क्री धातोः उत्पत्ति अनुकूलो व्यापारः व्यापारजन्यं फलम् उत्पत्तिः, तद् उत्पत्ति रूपस्य फलस्य आश्रयः जगत् इति। एवञ्च प्रकृते क्री धातुजन्यं क्री